अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत् यूयं मम। ॐ हनुमानं जनिसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्त्यार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेत्थवा त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत् यूयं मम। ॐ हनुमानं जनिसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्त्यार्ते विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेत्थवा त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां
किं करिष्यत् यूयं मम। ॐ हनुमानं जनीशूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतम्। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतारभक्त्यार्ते विमोचन महाभुज। कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेत्थवा। त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत् यूयं मम। ॐ हनुमानं जनीशूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतम्। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतारभक्त्यार्ते विमोचन महाभुज। कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेत्थवा। त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत संकटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत् यूयं मम। ॐ हनुमानं जनीशूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतम्।
यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्त्यार्थे विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेत्थवा त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणाधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्य सहायो मां किं करिष्यत् यूयं मम ॐ हनुमानं जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्त्यार्थे विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेत्थवा त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत सङ्कटात्